अथ एकादशम् काण्डम् ॐ अग्नेयाय स्वादे जन्माभिधेयम् ब्रह्मौदनम् वाचति पुत्रकाः सप्तर्षयोः भूदर्षस्ते त्वाहारम् प्रजया सहेः कृणुतपूर्वम् रेषणस्य कायोद्रोधारिता वाच वच्छ अयमग्निः प्रेतनाशात् सुवीरोजेन देवाः सहम् तदस्योः अग्नेज निष्ठामहे वीर्याय ब्रह्मोदनाय वक्रदेनादेन सप्तर्षयोस्ते त्वारीजनम् अस्यैरयम् सर्ववीरम् नियच्छ समिद्धो अग्ने समिधा समिध्यस्व विद्वान् देवाम् यज्ञया तेभ्यो हविश्रवयम् जातवेदमुत्तमम् नाकमधीरोहरेणम् क्लेशा भागो नीतो यः पुरावो देवानाम् पितॄणाम् मध्यानाम् वंशान् जानेद्वम् विभजापितान् भोजो देवानाम् सजिमाम् पारयामि अग्ने सहस्वानभिघोरभीरीतोऽन्यरुचन्द्रशतसहस्रा इयम् मात्रा वीरमानामिता च जातांस्ते बलिहितः कृणोत् साकम् स जातैः पयसासहैर्ध्युलुग्नीनाम् महते वीर्याय ओर्ध्वो नाकस्याधीरोहविष्टम् स्वर्गो लोकैर्यम् वदन्ति इयम् महे प्रतिगृह्णार्थमधिवीरीमनस्याः अथ गच्छेव सुमतस्य लोकम् एतौ ग्रामाणौ श्रीरायुङ्गे चर्मणिन्ध्यम् सौम्यजमानाय साधु अवध्यतीर्यमाम् प्रसन्नमोर्ध्वर्भवन्तिरोह ग्रहणग्रामाणौ सकतो वीरास्ताते देवायज्ञमनुः त्रयोवराय स्वम् वेणेरास्ते समृद्धिरामि इयन्ते शूरपुत्रा परापुनेयमाम् प्रतन्यभोस्यैरयम् सर्ववीरम् निरच्छ उपश्वासे ध्रुवये धीरराजूरम् निरिच्छद्धम् यज्ञिरासस्तुभैः श्रिया सर्वानानजिधर्वांशरामाधस्पदम् देशतस्वाहादयामि परेहिनादि पुनरेः शिप्रमहाम् त्वा गोष्ठोऽद्य रक्षद्वाय दासान् गृह्णीराज्यतमाज्ञिरासम् विभाज्यधीराजहीयात् ये मानगुरुजोषदशृम्भमानावत्तिष्ठनादि नवतम् नभस्व सुभक्तिपत्या प्रजया प्रजापत्या स्वागम् यज्ञप्रतिकुम्भम् गृभाय ओर्जो भागो निहितो यः पुरावीप्रतिष्ठावाहैता अये यज्ञोराविन्नादविप्रजादिव्यप्रसविद्विः अविद्धो अस्तु अग्ने जलयज्ञस्ताध्यरुक्षक्षतिस्तपष्ठस्तपसैरम् आर्षेया दैवाभिसङ्गत्य भागभिमन्तपष्ठादिभिस्तवन्तो शुद्धा पूता योषितो यज्ञिराजिमापष्ठर्मन्तु शुभ्राः अतः प्रजाम् न हुलान् पशोन्नः पक्तौ धनस्य सुकृताः वेतु लोकम् ब्रह्मणा शुद्धा उत ऊता घृते रसोमस्यांशवस्त्रन्दुलानिज्ञाः इवे अपः प्रवेशतः प्रवेगृह्णातुमश्चरलिमम् भक्ता सुकृताः वेतु लोकम् पुरप्रदस्वमहतामाहिम्ना सहस्रदृष्टस्तुकृतस्य लोके पितामहः पितरः प्रजापराहम् भक्तावञ्चदधस्ते अस्मि सहस्रदृष्टशतधारोक्षीतो ब्रह्मोदनो देवयानः स्वर्गः अमोम् सादधानि प्रजयाशैनाम् बलिहाराय मृणताम् मह्यमेव उदेहिवेदिम् प्रजयामर्धैनाम् मृतस्वर्षप्रदहम् देयेनाम् श्रिया सर्वानादिकर्मान् स्यामादस्पदम् देशतस्पादयामि अव्यावर्तस्वशुभिः सहैनाम् प्रत्ययेनाम् देवताभिः सहैः मा त्वा प्रापच्छमथो माभिः तारस्वे क्षेत्रे अन्येवाविराजात्
ऋतेन तष्टावन साहितेन ब्रह्मवरस्य अलीतावे दिरजे अंसद्दीन् शुद्धावरोधनम् साहाद दैवानाम् अदीतेन हस्ताम् सुजमेताम् द्वितीयाम् सप्तऋषयो भूतलोकम् सारात्राणिश्वरस्य निर्वेद्यामध्येनम् चिनोतो श्रीदन्ताहव्यमुपसीदन्तु दैवारिश्रव्याद्य पुनरेणाल्पसीद सोमेन भूतो जठरेण ब्रह्मणास्ते माले सम्प्रासिताः सोमराजन्याभ्यस्त ब्राह्मणोपसीदान् भूता योषितो यज्ञादिमा ब्रह्मणाम् हस्ते चतुर्थपशस्साधयामि यत्कामयिरमभिञ्जामि भोमिन्द्रो भरत्वान् सदरदारिदम् मे इदम् मे ज्योतिरमृतम् हिरण्यम् भक्त्वम् क्षेत्राकामधुभामयेना इदम् धनम् निदधे ब्राह्मणेषु कण्वे पन्थाम् पितृभृजः ूरम् एतम् शुश्रवणराजस्य भागवतो विद्मनिर्भागधेयम् श्राम्यतः प्रचरतो विद्युसंवरतः पन्थाम् सर्गवधीरोपरीयम् एतम् भात्परमापद्यत्तमम् नागम् परमेलो अन्यम् मे भोक्त्रा मरुतश्च सर्वे विश्वे देवाभिरक्षन्तु यज्ञम् दुहारम् सदमित्रपीनम् पुमाम् सन्धेनम् तदनम् नदीनाम् प्रजामृतत्वमुत दीर्घवायोः रायश्च बोधैरुपत्तारेण वृषभोः स्वर्गीणाम् गच्छ सुमताम् लोकेशीद तदनौतम् स्मृतम् समाधीरस्वारुतम्भरणायज्ञैरनो गच्छेम यज्ञम् नाशेतिष्ठन्तमयि सप्तरश्मवो येन देवाज्योतिषाज्ञामुदायम् ब्रह्मोधनम् मत्वा सुकृतस्य लोकम् तेन येष्म सुकृतस्य लोकम् स्वरारोहम् त्वभिराजमुत्तमम् सुरे क्रोष्ठे माधरीराणि कर्तमधिक्रारेभ्यो रुद्रेभ्यो ये च कृष्णाश्यवाः भक्षीतास्ते पशुपदेवयांसि देविषासे मारीदन्ता क्रन्दारे प्राणाय राष्ट्र देवभरोपाय नमस्ते रुद्रजन्म सहस्राक्षाया पुरस्तारेणोत्तरादधरा दिवस्पर्यन्तरिक्षाय नमः मुखाय ते पशुपते यानि चक्षोषेव त्वचे रूपाय सन्दृशे प्रवेशीनाय ते नमः अङ्गेभ्यस्त उदराय विबाया आस्याय ते भद्रोषन्धाय ते नमः अस्त्राणीयधिखण्डेन सहस्राक्षेण वायिना रुद्रेणक्तो विश्वदावायवाग्निः परेरणक्तो नो भानोऽभिमानस्तनोऽस्मस्मै चतुर्नमो अष्टयुक्तो भवाय रक्तः पशुपते नमस्ते तमेव
पञ्च पशवो विभक्ता गावो श्वा पुरुषाजावयः तव चतस्रः प्रतिशस्तवद्योस्तव पृथिवेदमुद्रोर्वा आन्तरिक्षम् तदेदम् सर्वमात्मन्मद्यत्राणपृथिवेव पुनः कोशोधानस्तवायम् यस्मिन् इमा विश्वाभुवनान्यन्तः सर्वमृणवजुवते नमस्ते परः कोष्टारोहाश्वानः परोऽयम् तधरदोश्याः धनुर्दिवर्षेदम् हिरण्ययम् सहस्रग्रीधरशिखण्डिम् रुद्रस्येतश्चरदेवहेतस्तस्यैरमोदयमस्यान्देहे एतः यो ओभयादोषयते त्वाम् रुद्रविचिरेषवे पश्चादनप्रयम् शेतम् यद्धश्च पदरेव भवानुद्रौ सयुजाः संविधाना उभानुद्रौ जनतो वीर्याय ताभ्यान्नमोदयमस्यान्देहे नमस्ते स्पालने नमोऽस्तु पालयते नमस्ते रुद्रनिष्ठदासेनाजोतते नमः नमस्तायम् नमः प्रातर् नमो रात्र्या नमो दिवा भवाय शोभाभ्यामकरम् नमः सहस्राक्षमादिपश्यम् पुरस्तात् रुद्रपश्यम् तम् बहुधा वे पश्यम् गोपारामजिह्वयजमानम् श्यामाश्वम् कृष्णमसीतम् हृणन्तम् भीमम् रथम् केशिनः पालयन्तम् पूर्वे प्रदेहे भो नमोऽस्मस्मै मानोभिस्रामत्यम् देवहेतुम् मानः पुनः पशुपते नमस्ते अन्यत्रास्मद्दिव्याम् शाखाम् विधो मानोऽहिंसेरधीनाम् द्रोहे मात्मया समारामहे मानो दोषोपरोषेण मारे धोराजाविषो अन्यत्रोदयविवर्तयविहारोणा प्रजाञ्जनहे यश्च तक्मातासीताहेतिरेकमश्वस्यैव विषणक्रन्दये अभिमोर्वम् निर्णयते नमोऽस्त्वस्मै यो ृणन्दे तस्मै नमो दशविश्वपरे तुभ्यमारण्याः पशवो मृगावने हितांसाः सोपर्णाश्च गुणायांसि तव दक्षम् पशुपदे अस्वान्तस्तुभ्यम् चरन्ति दिव्यामोधे शिंशुमाराजगराः पूरेकयाजामत्स्यारजसारेभ्यो अस्य रथि न तेन दूरम् न परिष्टास्ते ते भव सद्यः सर्वान् परे पश्यति भोरिम् पूर्वस्माद्धाम् श्रुत्रस्मिन् समुद्रे मानोरुद्रतक्मनामा विषयमानस्रम् स्वाधीयेनाग्निनाः अन्यत्रास्मद्विद्युतम् पादयिताम् भवो दिवो भवैषे पृथिव्या भवामप्रभुर्वान्तरिक्षम् तस्यै नमोदमस्यान्देहे एतः भवराजन्यजमानाय वृणवयोनादिपशुमदर्भोध यश्वद्दधादि सन्ति देवादिति चतुष्पदे द्विपदे श्रवण मानो महान्तमुतमानोः अर्भकम् मानो वहन्त उतमानोः वक्ष्यतः मानो हिंसे पितरम् मातरम् च स्वाम् तन्मम् रुद्रमारीरिषाणः रुद्रस्यैरवकारेभ्यो हंसोक्तैरेभ्यः इदम् महास्येभ्यस्वभ्यो नमः नमस्ते घोषिणेभ्यो नमस्ते केषिणेभ्यः नमो नमस्कृताभ्यो नमः सम्भुञ्जतेभ्यः नमस्ते वरेभ्यस्वस्तिराभयम् जनः तस्यो धनस्य बृहस्पतिशिरो ब्रह्ममुखम् व्यावापृथिवीश्रोत्रे सौर्याचन्द्रहसावृक्षेणाः चक्षुर्मुसलम् कामलोकरम् दिलिश्वर्पीरेश्वरभक्ताभिरे अश्वाः खनागास्तण्डुलाशकास्तुषाः कः
ब्रह्मीकरणाश्रभ्रम् श्यामयोस्य मांसानि लोहितमस्य लोहितम् तमभस्म हरितम् अन्नः पुष्करमस्य गन्धः खः पात्रम् श्यांसाभिषयलोक्ये आन्त्राणि यत्र बहुदाहरत्राः इदमेव वृद्धिराध्यमानस्योदरस्य चौरविधानम् श्रीमात्मशमस्यो मध्यम् ऋतम् हस्तामनेजनम् कुल्योपमनेजनम् ऋजाकुञ्जनिहितार्तिज्जनप्रेषिता ब्रह्मणा परिगृहीतासाम् नापरिगोढा बृहदायवनम् रथम् धरम् दर्वीः ऋतमः प्रत्तार आस्तयास्तमिन्धरे चरम् पञ्चविलमुखम् धर्म यस्मिन् समुद्रायाम् श्रुताः यस्य देवादौष्टशीतयाः रन्तोदरस्य वृक्षाविलास्य महिमान् सयोदरस्य महिमानम् विद्यात् नाल्पैरिब्रोहान्नालोपयशनैति वेदम् च किञ्चयति यावद्दाताभिमलस्येत कन्नादेवते ब्रह्मवादिनो वदम् विवाहम् च मोदनम् प्राये प्रणत्यरञ्जामिरे त्वमोदनम् प्राये स्वामोदनादि पराञ्जम् चैरम् प्राये प्राणास्त्वाहास्यन्ते प्रत्यञ्जम् चैरम् प्राये रमाणास्त्वाहास्यन्ते ततश्चैनमन्येन शेष्णा प्राशेर्येन चैतम् पूर्वर्षण प्राश्नन् ज्येष्ठतस्ते प्रजामरिष्यतीत्येन वाह तम् वाहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् बृहस्पतिना शेष्णा तेनैनम् प्राशेषम् तेनैनवजीयमम् एष वावो धनः सर्वाहङ्गः सर्वपरुः सर्वतनोः सर्वाहङ्गदेव सर्वपरुः सर्वतनोः सम्भवति च देवम् वेद तदस्तैनमन्याभ्याम् श्रोत्राभ्याम् प्राशीर्याभ्याम् चैतम् पूर्वर्षरप्राश्नम् बहिरो भविष्यसीत्येन वाह तम् वा अहम् नार्वाञ्चन्न पराहञ्चम् न प्रत्यञ्चम् द्यावाः पृथिवीभ्याम् श्रोत्राभ्याम् ताभ्याः वेदम् प्राशेषम् ताभ्याः वेदमजीगमम् एष वावोः धनः सर्वाहङ्गः सर्वपरुः सर्वतनोः सर्वाहङ्गदेव सर्वपरुः सर्वतनोः सम्भवति च देवम् वेद ततश्चैनमन्याभ्याः वक्षेभ्याम् प्राशेर्याभ्याम् चैतम् पूर्वर्षरप्राश्नम् अन्धो भविष्यसीत्येन वाह तम् वाहन्नार्वाञ्चम् न पराञ्चम् न प्रत्यञ्चम् सूर्याचन्द्रमसाभ्याः वक्षेभ्याः ताभ्याः वेदम् प्राशेषम् ताभ्याः वेदमजीगमम् एष वावोः धनः सर्वाहङ्गः सर्वपरुः सर्वतनोः सर्वाहङ्गदेव सर्वपरुः सर्वतनोः सम्भवति यदेवम् वेद ततश्चैनमन्येन मुखेन प्राशेर्येण चैतम् पूर्वर्षरप्राश्नम् मुखतस्ते प्रजामरिष्यतीत्येन वाह तम् वाहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् ब्रह्मणा मुखेन तेनैनम् प्राशीषम् तेनैनमजीगमम् एष वावो धनः सर्वाहङ्गः सर्वपरः सर्वतनोः
सर्वाङ्गदेवसर्वपुरुःसर्वतनोस्सम्भवति च देवम् वेद ततस्तेन मन्यजाः जिह्वजा प्राचीर्यजाः चैतम् पूर्वर्षरप्राश्चन् जिह्वादेः मरिष्यतीत्येन वाः तम् वाहन्नार्वाञ्चम् न पराञ्चम् न प्रत्यञ्चम् अग्नेर्जिह्वजाः तैहीनम् प्राशीषम् तैहीनमजीगमाम् एष वावोः धनः सर्वाहङ्गः सर्वपरुः सर्वतनोः सर्वाहङ्ग एव सर्वपरुः सर्वतनोः सम्भवति एवम् वेद ततश्चैन मन्यैर्दन्तैः प्राशीर्यैश्चैतम् पूर्वर्षरप्राश्चम् दन्ताश्चेषत्स्यन्तीत्येन वाः तम् वाहन्नार्वाञ्चम् न पराञ्चम् न प्रत्यञ्चम् ऋतुभिर्दन्तैः तैरेणम् प्राशीषम् तैरेणमजीगमाम् एष वावोः धनः सर्वाङ्गः सर्वपरुः सर्वतनोः सर्वाङ्ग एव सर्वपरुः सर्वतनोः सम्भवति एवम् वेद ततश्चैन मन्यैः प्राणापानेः प्राचीर्यैश्चैतम् पूर्वर्षरप्राश्नम् प्राणापानास्त्वाहास्यन्तीत्येन वाः तम् वाहन्नार्वाञ्चम् न पराञ्चम् न प्रत्यञ्चम् चतुर्भिर्प्राणापानैः तैरेणम् प्राशीषम् तैरेणमजीगमम् एष वावोः धनः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्गदेव सर्वपरः सर्वतनोः सम्भवति देवम् वेद ततश्चैन मन्येरव्यचयसा प्राशीर्येण चैतम् पूर्वर्षरप्राश्नम् राजयक्ष्मस्त्वाहरिष्यतीत्येन वाः तम् वाहन्नार्वाञ्चम् न पराञ्चम् न प्रत्यञ्चम् अन्तरिक्षेण व्यचयसा तेनैहीनम् प्राशीषम् तेनैहीनमजीगमम् एष वावोः धनः सर्वाङ्गः सर्वपरुः सर्वतनोः सर्वाहङ्गदेव सर्वपरुः सर्वतनोः सम्भवति देवम् वेद तदश्चैन मन्येन पृष्ठेन प्राचीर्येण चैतम् पूर्वर्षरप्राश्नम् विद्युत्वा हरिष्यदीत्येन वाः तम् वाहन्नार्वाञ्चम् न पराञ्चम् न प्रत्यञ्चम् दिवापृष्ठेन तेनैहीनम् प्राशीषम् तेनैहीनमजीगमम् एष वावोः धनः सर्वाहङ्गः सर्वपरुः सर्वतनोः सर्वाहङ्गदेव सर्वपरुः सर्वतनोः सम्भवति एवम् वेद ततश्चैन मन्येनोरसा प्राशीर्येण चैतम् पूर्वर्षरप्राश्चम् कृष्यानराहस्यशीत्येन वाः तम् वाहन्नार्वाञ्चम् न पराञ्चम् न प्रत्यञ्चम् पृथिव्योरसा तेनैहीनम् प्राशेषम् तेनैहीनमजीगमान् एष वावोः धनः सर्वाहङ्गः सर्वपरुः सर्वतनोः सर्वाहङ्गरेव सर्वपरुः सर्वतनोः सम्भवति एवम् वेद ततश्चैन मन्येनोदरेण प्राचीर्येण चैतम् पूर्वर्षरप्राश्नम् उदरदारस्त्वाहरिष्यतीत्येन वाः तम् वाहन्नार्वाञ्चम् न पराञ्चम् न प्रत्यञ्चम् सत्येनोदरेण तेनैहीनम् प्राशेषम् तेनैहीनमजीगमम् एष वावोः धनः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्गदेव सर्वपरः सर्वतनोः सम्भवति एवम् वेद ततश्चैन मन्येन वस्तिना प्राशीर्येण चैतम् पूर्वर्षरप्राश्नम् अप्सुमरिष्यसीत्येन वाः तम् वाहन्नार्वाञ्चम् न पराञ्चम् न प्रत्यञ्चम् समुद्रेण वस्तिनाः तेनैहीनम् प्राशीषम् तेनैहीनमजीगमम् एष वावोः धनः सर्वाहङ्गः सर्वपरुः सर्वतनोः सर्वाहङ्गदेव सर्वपरुः सर्वतनोः सम्भवति एवम् वेद तदश्चैरमन्याभ्याः पूर्वभ्याम् प्राचेर्याभ्याम् चैतम् पूर्वर्षरप्राश्नम्
ऊरूते मनिष्यत इत्येह नमः तं वाहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् मित्रावरोणलोरोरुभ्याम् ताभ्यावेनम् प्राशेषम् ताभ्यावेनमजेगमम् एष वावोदरः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्ग एव सर्वपरः सर्वतनोः सम्भवति च देवम् वेद तदस्तेन मन्याभ्यावष्टीवद्भ्याम् प्रायेर्याभ्याम् चैतम् पूर्वर्षद प्राश्चन् श्रामो भविष्यसीत्येनाः तम् वाहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् त्वष्टोरष्टीवद्भ्याः ताभ्यामेनम् प्राशेषम् ताभ्यामेनमजीयमम् एष वावोदरः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्गदेव सर्वपरः सर्वतनोः सम्भवति एवम् वेद तदश्चैरमन्याभ्याम् पादाभ्याम् प्राचीर्याभ्याम् चैतम् पूर्वर्षरप्राश्नन् बहुलारी भविष्यसीत्येनमः तम् वाहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् अश्विनः पादाभ्याम् ताभ्यामेनम् प्राशेषम् ताभ्यामेनमजीगमम् एष वावोदरः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्गदेव सर्वपरः सर्वतनोः सम्भवति एवम् वेद ततश्चैरमन्याभ्याम् प्रपदाभ्याम् प्राशीर्याभ्याम् चैतम् पूर्वर्षरप्राश्नन् सर्वस्वाः हरिष्यसीत्येनमः तम् वाहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् सवितप्रपदाभ्याम् ताभ्यामेनम् प्राशेषम् ताभ्यामेनमजीगमम् एष वावोदरः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्गदेव सर्वपरः सर्वतनोः सम्भवति एवम् वेद तदश्चैरमन्याभ्याम् हस्ताभ्याम् प्राशीर्याभ्याम् चैतम् पूर्वर्षरप्राश्नम् ब्राह्मणम् हरिष्यसीत्येनमः तम् वाहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् ऋतस्य हस्ताभ्याम् ताभ्यामेनम् प्राशेषम् ताभ्यामेनमजीगमम् एष वावोदरः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्गदेव सर्वपरः सर्वतनोः सम्भवति देवम् वेद ततश्चेन मन्यराः प्रतिष्ठया प्राशीर्ययाः चैतम् पूर्वर्षरप्राश्नम् अप्रतिष्ठानो मनुष्यसीत्येनमः तम् वाहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् सते प्रतिष्ठाय तलैहीनम् प्राशीषम् तलैहीनमजीगमम् एष वावोदरः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्गदेव सर्वपरः सर्वतनोः सम्भवति देवम् वेद एतद्वये वृद्धस्य विष्टपर्यदोहोदनः प्रध्रणोः को भवति वृद्धस्य विष्टभिश्रजते देवम् वेद एतस्माद्वावोहोदनात्रयस्त्रिंशतम् लोकान्निरुन्मील प्रजापतिः तेषाहम् प्रज्ञानाय यज्ञमसृजत स एवम् विदुर उपद्रष्टा भवति प्राणम् रुणद्धि न च प्राणम् रुणद्धि सर्वज्ञानिम् दीहीयते न च सर्वज्ञानिम् दीयते पुरैरम् जलसः प्राणो जहाति प्राणाय नमो यस्य सर्वमिदम् वशेः यो भूतः सर्वस्येश्वरो यस्मिन् सर्वम् प्रतिष्ठितम् नमस्ते प्राणखण्डाय नमस्ते स्तनयित्रवे नमस्ते प्राणविद्युते नमस्ते प्राणवर्षते यत्प्राणस्तनयितृणाः विक्रन्दत्योषधीः समीहीयन्ते गर्भाहम् दधतेऽथोः बह्वीर्विजाहायन्ते यत्प्राणविता वागते विक्रन्दत्योषधीः सर्वम् तदा प्रमोदते यत्किञ्च भोम्यामधि यदा प्राणोऽभ्यवर्षेद्वर्षेण पृथिवीम् महीम्
पशवस्तत्रमोदम् ते महो मैनो भविष्यति अधिवृष्टावोटधन प्राणेन समर्वादिरम् आयुर्वेन प्रातिहीतः सर्वाः न सुरभीरकः नमस्ते स्वायते नमः अस्तु परायते नमस्ते प्राणनिष्ठराधीहीनाजोदते नमः नमस्ते प्राणप्राणते नमः अस्तु पारते पराधीनाहारते नमः प्रदीजीनाहारते नमः सर्वस्मैन जगन्नमः जाते प्राणप्रियातनोर्योते प्राणप्रेरसि अतो यद्धेण जगन्तवर्तस्य नो देहि जीवते प्राणः प्रजा अनुवस्ते पिता पुत्रमेव प्रियम् प्राणो हय सर्वस्येश्वरो यच्च प्राणतिरच्छन प्राणो मृत्युः प्राणस्तग्मा प्राणम् देवा उपासते प्राणो हय सत्यवादिरमुत्तमे लोकादधते प्राणो विराट् प्राणो देष्टे प्राणम् सर्व उपासते प्राणो हय सूर्यश्चन्द्रमाः प्राणवाहो प्रजापतिम् प्राणवानो वीरवान् प्राणमुच्यते यवेह प्राणाहीतो बालो व्रीहिरुच्यते अपाहरति प्राणति पुरुषो गर्भे अन्तरा यदा त्वम् प्राणजन्मस्य सजायते पुनः प्राणमाहुर्मातरिश्वाहारम् मातोः प्राणमुच्यते प्राणेः भूतम् भव्यम् च प्राणे सर्वम् प्रतिष्ठितम् आसर्वणीयाहम् गिरधेर्दैवीहिर्मनुष्य जागुता ओषधः प्रजायन्ते यदा त्वम् प्राणजन्मसि यदा प्राणो अभ्यवर्षेद्वर्षेण पृथिवीम् महीम् ओषधः प्रजायन्ते सोयाः काश्च विरुधाः यस्ते प्राणैरम् वेदस्मिंश्चासि प्रतिष्ठितः सर्वे तस्मै बलिम्भरानमुष्मिल्लोकमुत्तमे यथा प्राणबलिहृतस्तभ्यम् सर्वाः प्रजानिमाः एवा तस्मै बलिम्भरान्यस्ताः शृणवत्सुश्रवः अन्तर्गर्भश्चलति देवता स्वाभूतो भूतः सवो जायते पुराः स भूतो भव्यम् भविष्यत्पिता पुत्रम् प्रवीवेशा शचीभिः एकम् पादम् नोत्खेदति सलिलाद्धम् स उच्चरम् यदङ्गसदमुत्खिदेन्नैवाद्यनश्वस्यान्न रात्रीनाः स्यान्न व्युच्छेत् कदाचन अष्टाचक्रम् वर्तदलेकनेऽपि सहस्राक्षरम् प्रपुरोरि पश्चात् अर्धेन विश्वम् भवनम् जजानजलस्यार्धम् करतमः स केतुः यो अस्य विश्वजम् मरजीषे विश्वस्य चेष्टतः अन्येषु क्षिप्रथम् वने तस्मै प्राण नमोऽस्तु ते यो अस्य सर्वजम् मरजीषे सर्वस्य चेष्टतः अतन्द्रो ब्रह्मणाधीर प्राणो मानो तिष्ठतु ऊर्ध्वः सुप्तेषु जागारनुतिरिजम् निपद्यते न सुप्तमस्य सुप्तेष्वनुशुश्राव कश्चन प्राणमामत्परिजावृतो न मदन्यो भविष्यसि अपाङ्गर्भमिव जीवसे प्राणभद्रावि त्वामणि ब्रह्मचारीष्णंश्चरतिरोदसि उभे तस्मिन् देवास्तम्मनसो भवन्ति सदाधारपृथिवीम् दिवम् च साचार्याम् तपसा पिपर्ति ब्रह्मचारिणम् पितरोः देवजना पृथक् देवाः संयन्ति सर्वे गन्धर्वारे नमन्वाहारन्त्रयस्त्रिंशत्त्रिशता षट्सहस्रा सर्वान् स देवांस्तपसा पिपर्ति आचार्य उपनयमानो ब्रह्मचारिणम् कृणुते गर्भवन्तः तम् रात्रेः स्तिस्र उदरे विभर्तितम् जातम् द्रष्टुमभितम् जन्देवाः इयम् सवित्रेऽधिवेद्यावर्दिते योतान्तरिक्षम् सविधाः प्रणाति ब्रह्मचारी सविधा मेखलजाश्रमेण लोकांस्तपसा विभर्ति पूर्वो जातो ब्रह्मणो ब्रह्मचारी धर्मम् वसाहारस्तपसोदतिष्ठते तस्माज्जातम् ब्राह्मणम् ब्रह्म ज्येष्ठम् देवाश्च सर्वे अमृतेन साकम्
ब्रह्मचार्येति समिधा समिद्धः काष्ठम् वसाः नो दीक्षितो दीर्घश्मश्रुः स सज्जरेति पूर्वस्मादुत्तरम् समुद्रम् लोकान् सङ्गृह्य बहुराचरिकृत ब्रह्मचारी जनयन् ब्रह्मापो लोकम् प्रजापतिम् परमेष्ठिनम् विराजम् गर्भो भूत्वा अमृतस्तजो नागिन्द्रो भूत्वा सो रामस्ततः आचार्यस्तदक्षनभासी उभे उर्वी गम्भीरे पृथिवीम् दिवम् च ते रक्षति तपसा ब्रह्मचारी तस्मिन् देवाः सम्मानसो भवन्ति इमाम् भूमिम् पृथिवीम् ब्रह्मचारी भिक्षामाजभारप्रथमो दिवम् च ते कृत्वा समिधामुपास्ते तयोरार्पिता भुवनानि विश्वाः अर्वागण्यः परो अन्यो दिवःस्पृष्टाद्गुहाः निधीनिहीतौ ब्राह्मणस्य कौ रक्षति तपसा ब्रह्मचारी तत्केवलम् कृणुते ब्रह्म विद्वान् अर्वागण्ययितो अन्यः पृथिव्या अग्ने समेतो नभसि अन्तरे मे तयोश्रयन्ते रश्मयोधिदृढास्ताना तिष्ठति तपसा ब्रह्मचारी अभिक्रन्दम् स्तनयम् नरोणश्चीतिङ्गो बृहच्छेपोऽनुभोजभार ब्रह्मचारी चिञ्चति सारो रेत पृथिव्याम् तेन जीवन्ति प्रदिशश्चतस्रः अग्नौ सूर्ये चन्द्रमासि मातरिष्वन् ब्रह्मचार्या आप्सु समिधमादधाति दासाः मध्येम् श्रीमृतगभ्रेतरम् दिदासामाज्यम् पुरुषो वर्षमापाः आचार्यो वृत्युर्वरुणः स्वमवोषधरपराः जीवोलाः आसन् सत्त्वाः नस्तैरिदम् स्वा आराभृतम् अमाघृतम् क्रीणुते केवलमाचार्यो भूत्वा वरुणो यद्यदिच्छत्प्रजापतौ तद्ब्रह्मचारी प्रायच्छत्स्वान्मित्रो अध्यात्मनः आचार्यो ब्रह्मचारी ब्रह्मचारी प्रजापतिः प्रजापतिर्विराजति विराडिन्द्रो भवद्भि ब्रह्मचर्येण तपसा राजाः राष्ट्रम् विरक्षति आचार्यो ब्रह्मचर्येण ब्रह्मचारिणमिच्छते ब्रह्मचर्येण कन्याहायुवाहारम् विन्दते पतिम् अनड्वान् ब्रह्मचर्येणाश्वो घासम् जिहीर्षति ब्रह्मचर्येण तपसा देवा मृत्युमपाघ्नता इन्द्रोह ब्रह्मचर्येण देवेभ्यः स्वा आराभरत् ओषधजो भूतभव्यमहो रात्रे वनस्पतिः संवत्सरसहर्गभिस्ते जाता ब्रह्मचारिणाः पार्थिवा दिव्याः पशव अरण्या ग्राम्याश्च ये अवक्षाः पक्षिणश्च ये ते जाता ब्रह्मचारिणाः पृथक् सर्वे प्राजापत्याः प्राणानात्मसो बिभ्रति तान् सर्वान् ब्रह्म रक्षति ब्रह्मचारिण्याभृतम् देवानामेतत्त्वरिषोदमनभ्यारूढम् चलति रोचमानम् तस्माः जातम् ब्राह्मणम् ब्रह्मज्येष्ठम् देवाश्च सर्वे अमृतेन साकम् ब्रह्मचारी ब्रह्मभ्राजद्विभक्ति तस्मिन् देवाधिविश्वे समोताः प्राणापानौ जनयन्नाज्ञानम् वाचो मनोहृदयम् ब्रह्म मेधा चक्षुश्रोत्रम् यशोः अस्मासु धेह्यन्नम् रेतो लोहितमुदरम् तानि कल्पद्ब्रह्मचारी सलिलस्य पृष्ठे तमो तिष्ठत्तप्यमाहारः समुद्रे सस्नातो बभ्रुपिङ्गलपृथिव्याम् बहुरोचते अग्निम् रोहो वो वनस्पतिरोषधीरुतविरुधाः इन्द्रम् बृहस्पतिम् सौर्यम् तेनो मुञ्चन्तुम् हरतः ब्रोमो राजानम् वरुणम् मित्रम् विष्णुमथोभगम् अंशम् विवस्वन्तम् रोमस्तेनो मुञ्चन्तुम् हरतः ब्रोमो देवम् स वितारम् धातारमुतभूषणम् तक्षाहारमग्निगम्भोमस्तेनो मुञ्चन्तम् हरतः गन्धर्वाप्सरसो ब्रोमो अश्विना ब्रह्मणस्पतिम्
अर्यमानामजो देवस्तेनोः मुञ्चन्तम् भरतः अहोरात्रे इदम् ब्रोमः सूर्याजम् देवताः बुभा विश्वानादित्यान् ब्रोमस्तेनोः मुञ्चन्तम् भरतः वागम् ब्रोम पर्जन्यमन्तरिक्षपथो दिशाः आशाश्च सर्वाः ब्रोमस्तेनोः मुञ्चन्तम् भरतः मुञ्चन्तो वासपथ्या अहोरात्रे अथो उषाः सोमो वा देवो मुञ्चतुजमाहुश्चन्द्रमादिति पार्थी वा दिव्याः पशव आरण्या उदरे मुदाः शकुन्तान् पक्षिणोः ब्रोमस्तेनोः मुञ्चन्तम् भरतः भवा सर्वामिदम् ब्रोः वो रुद्रम् वा शुभनिश्चयः किशोर्यायेषाम् संविद्मदानः सन्तु सदाः शिवाः दिवम् ब्रोमो नक्षत्राणि भूमिम् यक्षाणि पर्वतान् समुद्रानद्यो वेशन्तास्तेनोः मुञ्चन्तम् भरतः सप्तर्षेम् वा इदम् ब्रोमो वो देवेः प्रजापतिम् इतरेण्यमश्रेष्ठाम् ब्रोमस्तेनोः मुञ्चन्तम् भरतः ये देवादिविशदोः अन्तरिक्षसदश्च ये पृथिव्याम् शक्राले श्रितास्तेनोः मुञ्चन्तम् भरतः आदित्या रुद्रावसवो दिविदेवा सर्वाणः अङ्गीरसोपनेषिणस्तेनोः मुञ्चन्तम् भरतः यज्ञम् ब्रोमो यजमानवृजः सामानिभेषजा यजोऽहम् जहोत्राः ब्रोमस्तेनोः मुञ्चन्तम् भरतः पञ्च राज्यानि मेरुधाम् सोमश्रेष्ठानि ब्रूमः गर्भो भङ्गोजमः सहस्तेनोः मुञ्चन्तम् भरतः अरायान् ब्रूमो रक्षांसि तत्त्वान् पुण्यजलान् पित्रेण मृत्योरेकशतम् ब्रूमस्तेनोः मुञ्चन्तम् भरतः मृतोन् ब्रूमो मरुदुपदीनात्रयमानृतान् समाः संवत्सरान्मासांस्तेनोः मुञ्चन्तम् भरतः एतदेवा दक्षिणः पञ्चात्प्राञ्च उदेत पुरस्तादुत्तराच्छक्रा विश्वे देवाः समेत्यतेनोः मुञ्चन्तम् भरतः विश्वाहम् देवानिदम् ब्रोम सत्यसन्धानता वृथाः विश्वाः विपत्नीभिः सह तेनोः मुञ्चन्तम् भरतः सर्वान् देवानिदम् ब्रोम सत्यसन्धारणावृथाः सर्वाभिपत्नीभिः सह तेनोः मुञ्चन्तम् भरतः भूतम् ब्रोम भूतपतिम् भूतानामुतयो बहि भूतानि सर्वाः सङ्गत्य तेनोः मुञ्चन्तम् भरतः या देवेः पञ्च प्रतिशो ये देवाद्वादशत्तमाः संवत्सरस्य चेदम् शास्तेन सन्तु सदाः शिवाः यन्मातरीरथक्रीतमृतम् वेदभेषजम् तदिन्द्रो अप्सुप्रावेशो दत्तभेषजम् उच्छिष्टे नाम रूपम् चोच्छिष्टे लोकाहीतः उच्छिष्ट इन्द्रश्चाग्निश्च विश्वमन्तः समाहीतम् उच्छिष्टे द्यावाः पृथिवीश्वम् भूतम् समाहीतम् आपः समुद्रमुच्छिष्टे चन्द्रमा वाताहीतः सन्नुच्छिष्टे अदंष्टोभो मृत्युर्वाज प्रजापतिः लोक्यामुच्छिष्टाय काव्रश्चत्रश्चाभिश्रीर्मणि दृढोदृम्भस्थिरोऽन्या ब्रह्म विश्वसृजोदश नाभिमिव सर्वतश्चक्रमुच्छिष्टे देवताः शिराः रक्षामयजुरुच्छिष्टमुद्गीत प्रस्तोतम् स्तुताम् हिङ्कारमुच्छिष्टे स्वरस्ताम् नोः मेदिष्टतम् मयि ऐन्द्राग्नम् पावमानम् महानाम् नेर्महाव्रतम् उच्छिष्टे यज्ञस्याङ्गान्यन्तर्गर्भाणिव मातरि राजसोऽयम् वाजपेयमग्निष्टोमस्तदध्वरः अर्काश्वमेधावुच्छिष्टे देववर्हिर्मदिन्द्रमः अज्ञाधेनमथोः दीक्षाकामप्रच्छन्दसासः उत्सन्ना यज्ञाः सत्रान्युच्छिष्टेऽधि समाहिताः अग्निहोत्रम् च षकारो प्रदन्तवाः
रक्षेदेष्टम् पुहोत्रम् चोच्छिष्टेधि समाहिताः एकरात्रोद्विरात्रः सद्यक्रीरुक्षाः भोतम् निहितमुच्छिष्टे यज्ञस्याणो हि विद्यजाः चतुरात्रः पञ्चरात्रः षड्रात्रश्चोभयः सह षोडशीसप्तरात्रश्चोच्छिष्टाज्ञिरे सर्वे ये यज्ञामृते हिताः प्रतिहारो निधनम् विश्वजिच्चाभिजिच्च यः साह्नादिरात्रमुच्छिष्टे द्वादशाहो विधर्मणि सोनृता सन्नति क्षेमस्पथोर्जामृतम् सहाः उच्छिष्टे सर्वे प्रत्यञ्चः कामे रतादृपः बभूवे समुद्रावच्छिष्टे श्रुतादिपाः आसूर्यो भात्युच्छिष्टे होरात्रे विदम्मदि उपहव्यम् विशोभन्तये च यज्ञागुहाहिताः विभर्ति भर्ता विश्वस्योच्छिष्टो जनितः पिता पिता जनितुरुच्छिष्टोऽसो पौत्रः पितामहः सक्षीयति विश्वस्येषाः नो वृषा भूम्याः मदिज्ञाः विदम् सत्यम् तपोः राष्ट्रम् शपो धर्मश्च कर्म च भूतम् भविष्यदुच्छिष्टे वीर्यम् लक्ष्मीर्बलम् बले समृद्धिरो जागो दिक्षत्रम् राष्ट्रम् षडुर्व्याः संवत्सरोद्युच्छिष्टैडाः प्रैषाग्रहाः हरिः चतुर्होताराः प्रियश्चातुर्मास्यानि नीविदाः उच्छिष्टे यज्ञाहोत्राः पशुबन्धास्तदृष्टायः अर्धमासाश्च मासाश्चार्थमादिभिः सह उच्छिष्टे घोषणीरापस्तनयत्रुश्रुतिर्मही शर्करास्यकता अश्वाहारघोषधजो मेरुदस्त्रणाः अभ्राणि विद्युतो वर्षमुच्छिष्टे संश्रेताश्रिता राज्यप्राप्यस्तमाहाप्तिर्व्याहाप्तिर्महाजयधतुः अद्याप्तिरुच्छिष्टे भूदिष्टाहिता निहिता हिता यच्च प्राणति प्राणेन यच्च पश्यति चक्षुषा उच्छिष्टाज्ञिरे सर्वे दिवि देवादिविश्रिताः विरस्रामाहारिच्छन्दांसि पुराणम् यजूषासः उच्छिष्टाज्ञिरे सर्वे दिवि देवादिविश्रिताः प्राणापानो चक्षुश्रोत्रपक्षिदिश्चक्षिदिश्चरा उच्छिष्टाज्ञिरे सर्वे दिवि देवादिविश्रिताः आनन्दमोदाः प्रमुदो भीमोदयमुदश्च ये उच्छिष्टाज्ञिरे सर्वे दिवि देवादिविश्रिताः देवाः पितरोः मनुष्याः गन्धर्वाप्सरसश्च ये उच्छिष्टाज्ञिरे सर्वे दिवि देवादिविश्रिताः यन्मन्युर्जायामावहत्सङ्कल्पस्य गृहादधि कादन्यन्याः केवलाः कवुज्येष्ठवरो भवद तपश्चैवास्तान् कर्म चान्तर्म हत्यान्नवे तादन्यन्यास्ते वरा ब्रह्मज्येष्ठवरो भवद न चेषागमजायम् तदेवादेवेभ्यः पुरा यो एतान् विद्यात् प्रत्यक्षम् स वा अद्य महद्वदे प्राणापानो चक्षुश्रोत्रपक्षीतिश्चक्षितिश्च या ज्ञानो दानो वाङ्मनस्ते वा गोतिमावहन् अजाताबोधो धाता बृहस्पतिः इन्द्राग्नी अश्विना तर्हि कन्दे ज्येष्ठमुपासत तपश्चैवास्ताम् कर्म चान्तर्म हत्यान्नवे तवो यज्ञे कर्मणस्तत्ते ज्येष्ठमुपासत एतादेद्भ्यो यः पूर्वायावद्धातर यद्वेदुः यो वेताम् विद्यान्नामधा समन्येत पुराणविद् कुत इन्द्रः कुतः सोमः कुतोः अग्निरजायत कुतः स्पष्टा समभवत् कुतोः धाताजायत इन्द्रालिन्द्रस्वोमात् सोमोः अग्नेरग्निरजायत त्वष्टाभयज्ञे त्वष्टुर्धातुर्धाताजायत एताः सन्दश जाता देवदेवेभ्यः पुरा पुत्रेभ्यो लोकम् दत्त्वा कस्मिंस्ते लोकाः सदे
यदा केशानस्थिस्ताव मांसम् मज्जानमाभारत शरीरम् कृत्वा पादवक्तम् लोकमनुप्रावीशत् कुतः केशान् कुतः स्नाव कुतो अस्थिन्याभारत अङ्गापर्वाणि मज्जानम् को मांसम् कुताभारत संसितो नाम ते देवाले सम्भारान् समभारन् सर्वम् संसिच्य मद्यम् देवाः पुरुषमावेशन् ऊरुवादावष्टीवन्तौ शिरोहस्तावतो मुखम् पृष्ठेर्मद्यविः पार्श्वेकस्तत्समदधादृशीः शिरोहस्तावतो मुखम् जिह्वाम् देवाश्च कीकसाः त्वया प्रावृत्य सर्वम् तत्सन्धासमदधान्महि यत्तच्छरीरमशयत्सन्धजा संहीतम् महद येनेतमद्यलोचते गोऽस्मिन् वर्णमाभारत सर्वे देवा उपाहासिक्षम् तदजानाद्मधूस्वती ईशावशस्य याजायासास्मिन् वर्णमाभारत यदा त्वष्टाप्यत्रेण पिता त्वष्टुर्यमुत्तरः गृहम् गत्वा मद्यम् देवाः पुरोषमावेशन् स्वप्नो वेतन्द्रेयम् निर्देतिष्वात्मानो नाम देवताः जलाखालत्यम् पालित्यम् शरीरमनुप्रावेशन् स्थेयम् दुष्कृतम् रेजिनम् सत्यम् यज्ञो यशोः बृहत् बलम् च क्षत्रमोजश्च शरीरमनुप्रावेशन् भूतिश्च भूतिश्च रातरोरातरश्च याः क्षुधश्च सर्वास्तृष्णाश्च शरीरमनुप्रावेशन् निन्दाश्च वा अनिन्दाश्च यच्छहन्ते दिनेति च शरीरम् श्रद्धा दक्षिणा श्रद्धा चानुप्रावेशन् विद्याश्च वा अविद्याश्च यच्चान्यदोपदेश्यम् शरीरम् ब्रह्मप्रावेशमाथो यजोः आनन्दामोदाः प्रमुदो भीमोदमुदश्च ये असो ननिष्ठाः नृत्तानि शरीरमनुप्रावेशन् आलापाश्च प्रलापाश्चाभिरापलपश्च ये शरीरम् सर्वे प्रावेशम् नायुजः प्रयोजाः प्राणापानौ चक्षुश्रोत्रमक्षितिश्चक्षितिश्च या ज्ञानो दानौ वान्मनः शरीरेण तनीयन्ते आशिषश्च प्राशिषश्च संशिषो वशिषश्च याः चित्तानि सर्वे सङ्कल्पाः शरीरमनुप्रावेशन् आस्नेयीश्च आस्नेयीश्च त्वरणाः कृपणाश्च याः उल्याः शुक्रास्थूल अपस्ताभिः भत्सावसादरम् अस्ति कृत्वा समिधापो असादरम् वेदः कृत्वाज्यम् देवाः पुरुषमावेशन् यापो याश्च देवताया विराट् ब्रह्मणा सह शरीरम् ब्रह्म प्रावेशच्छरीरेऽधिप्रजापतिः सौर्यश्चक्षुर्वातः प्राणम् पुरुषस्य विभेजिरे अथास्तेतमात्मानम् देवाः प्रायच्छन्नग्ने तस्मान्ते विद्वान् पुरुषमिदम् ब्रह्मेति मन्यते सर्वाह्यस्मिन् देवता गावो गोष्ठ इवासते प्रथमेन प्रमाणेन मेधा विश्वम् विगच्छति अदलेकेन गच्छत्यदलेकेन गच्छति हैकेन निषेवते अप्सुस्तेमासु वृद्धासु शरीरमन्तराहिताम् तस्मिञ्चवोऽध्यम् तदा तस्माच्छवोऽध्युच्यते ये बाहवो या इष बोधम् वदाम् वीर्याणि च असीन् परशूनायूधम् चित्ताकूतम् च यद्धृति सर्वम् तदर्बुदे त्वमित्रेभ्यो दृशे गोरोधारांश्च प्रदर्शय उत्तिष्ठत सन्नह्यध्वम् मित्रा देवजनायूयम् सन्दृष्टा गुप्तावस्सन्तु यानो मित्रान्यर्बुदे उत्तिष्ठत मारभेधा मादारसन्तानाभ्याः अमित्राणाम् सेना अभिदत्तमर्बुदे अर्बुदिर्नामयो देवैशानश्च न्यर्बुदिः याभ्यामन्तरिक्षमावृतमियम् च पृथिवीमहि
ताभ्यामिन्द्रमेदिभ्यामहम् निगमन्वेभिसेनया उत्तिष्ठत्तन्देवजनार्बुदे सेनजासः भञ्जन्नमित्राणाम् सेनाहम् भोगेभिः परिवारय सप्तजातान्यद्बुद उदाराणाम् समीक्षयन् ते भिष्टाज्ये हुते सर्वैरुत्तिष्ठ सेनया प्रतिज्ञानाश्रु मुखी क्रोधकन्नीचक्रोशतो विकेशी पुरुषे हरेरदिते अद्बुदे तव सङ्करिषन्ति करोकरम् मनसा पुत्रमिच्छन्ति परिम्भ्रातरमास्त्वान्द्रदिते अद्बुदे तव अहिक्लवाजाष्कमदा गृद्धाश्येनापतत्रिणाः ध्वांसाः शकुनयस्त्रप्यन्तमित्रेण समेक्षयन् रजिते अर्बुदे तव अथो सर्वम् स्वापदम् अक्षीकादृप्यदुद्यमीः पौरुषे येधिगुणपेरधिते अर्बुदे तव आगृह्णीतम् सम्बृहतम् प्राणापानान्यर्बुदे विभाषाघोषाः संयन्तमित्रेण समेक्षयन् रजिते अर्बुदे तव उद्वेपयसं यीजन्ताम् भिजामित्रान् संसृजा पुरुग्राहैर्वाङ्कैर्विद्यामित्रान्यर्बुदे मुह्यम् तेषाम् बाहवश्चित्ता कूतम् च लब्धरि मैषामुच्छेदिम् च नरदिते अर्बुदे तव प्रतिघ्नाः सन्धावन्तोरः पटोरावाः घ्नाः अघारिणीर्विकेश्योरुदध्याः पुरुषे हतेरधिते अर्बुदे तव सन्वदीरप्सरसो रूपरुदार्बुदे अन्तः पात्रेरीहतीम् वृषाम् दुर्निहितैषिणीः सर्वास्तार्बुदे त्वममित्रेभ्यो दृशे गोरुरांश प्रदर्शय खडूरे शङ्कयमाम् खर्वीकान् खर्ववासिनीः यवोदारा अन्तर्हीता गन्धर्वाप्सारदश्चरे सर्पायीतरजनारक्षांसि चतुर्दमुष्काम् चावदतः कुम्भमुष्काम् अभिमुखान् स्वभ्यसारेतोऽभ्यसाः उद्वेपयत्तमर्बुदे मित्राणामवोस्थितः जयांशरे विष्णुष्टामित्राम् जयतामिन्द्रमेदिनौ ब्रह्मीनोदीदर्शनाम् होतो मित्रोऽन्यर्बुदे अग्निनिर्बाधुः वशिकाजयन्तेर्यन्तु सेनया तयार्बुदे प्रणुत्तानामिन्द्रो हन्तु वरम् वरम् अमित्राणाम् सदेवजन्मामीणाम् उत्कसन्तु हृदयान्योद्ध प्राणमुदीषरो शौष्काश्च मनो वर्तताममित्रान् मोदमित्रिणाः ये च धीरा ये चाधीराः परान्तोऽवधिराश्च ये अवसा ये च तु पराधोऽवस्ताभिवादिनाः सर्वांस्तामर्बुदे त्वमित्रेभ्यो दृशे गोरोदानांश्च प्रदर्शन अर्बुदिश्च त्रिषन्धिश्चामित्रान्नो विविध्यताम् यथैषामिन्द्रवृत्तहर्हणाः वसदीपते मित्राणाम् सहस्रशः परस्पतेन्वानस्पत्यानोषधीरुधाः गन्धर्वात्सरसः सर्वान् देवान् पुण्यजनान् पित्रेर् सर्वांस्ताम् अद्बुदे त्वमित्रेभ्यो दिशे गोरोदारांश्च प्रदर्शन ईशाम् नो मरुतो देवादित्यो ब्रह्मणस्पतिः ईशाम् महिन्द्रश्चाग्निश्च धातामित्रप्रजापतिः ईशाम् वर्षयश्चक्रमित्रेण समेक्षयम् रजिते अद्बुदे तव तेषाम् सर्वे रामीशाना उत्तिष्ठत सन्नश्चध्वम् मित्रा देव जनायोजम् इमम् सङ्ग्रामम् सञ्जित्य यथा लोकम् विनिष्ठध्वम् उत्पुष्टिस्तन्नयध्वेतुभिः सह सर्पायितरजनारक्षाहम् समित्रानलोधावता ईशाम् वेदराज्यम् त्रिषन्धे अरुणैः केतुभिः सह ये अन्तरिक्षे ये दिवि पृथिव्या ये च मानवाः
त्रिषन्धेस्ते चेतसिदुर्नामान उपासताम् अयो मुखाः शुचि मुखासो लिकङ्कै मुखाः क्रव्यादो मातरम् भदासजम् पवित्रान् वज्रेण त्रिषन्धिना अन्तर्धेः जातवेदादित्यगुणवम् बहु त्रिषन्धेयम् सेना सुहितास्तु मे वशे उत्तिष्ठत्वम् देव जनाबोधे सेनयासः अयम् बलिर्वाहूत त्रिषन्धेराहूति प्रिया क्षितिपदी सन्ध्यदुषर्ये चतुष्पदी कृत्ये मित्रेभ्यो त्रिषन्धे सह सेनया धूमाख्ये संवदतु क्रुधुरन्नीत क्रोशतो त्रिषन्धे सेनयाचिते अरुणाः सन्तु एतवाः अवायन्ताम् पक्षिणो ये वयांस्यन्तरिक्षे दिविरेतरन्ति स्वापदो मक्षिकाः संरभन्ता मामादो गृद्धाः पुनरेरदन्ताम् या इन्द्रेण सन्धाम् समधत्ताम् ब्रह्मणा च बृहस्पते तया लिङ्गसन्धया सर्वान् देवानिरहोहितो जयतमामुताः बृहस्पतिराङ्गिरसर्षयो ब्रह्म संसिताः असुरक्षयणम् वठन् त्रिषन्धिम् दिव्याश्रयन् येनासो गुप्तादित्य उभाविन्द्रश्च तिष्ठतः त्रिषन्धिम् देवाः भजन्तौ च से चलायणा सर्वान् लोकान् समजयन् देवाहुत्यादया बृहस्पतिराङ्गिरसो वज्रम् यमलिङ्कतासुरक्षरणम् वधान् बृहस्पतिराङ्गिरसो वज्रम् यमलिङ्कतासुरक्षरणम् वधन् तेनाहमवोंसेनान्निलिम् पामि बृहस्पते मित्रान् हन्योजसा सर्वे देवात्यायन्ति देवश्यन्ति महत्कृताम् इमाञ्जोषद्धमाहूतिमितो जयतमामुताः सर्वे देवात्यायन्तृषन्धेराहूतिः प्रिया सन्धान्महतीम् रक्षसयाग्रे असूराजिताः वायुरमित्राणामिश्वग्राण्याम् च इन्द्रयेषाम् बाहून् प्रतिभरत्वमाशरकम् प्रतिधामिषम् आदित्ययेषामस्त्रम् विनाशयतु चन्द्रमायुतामगतस्य पन्था यदि प्रेजुर्देव पुरा ब्रह्मकर्माणिचक्रे तनोपानम् परिपाणम् कण्वानाय रूपोचिरे सर्वम् तदा रसङ्क्रधि कव्यादारुवर्तयन् मृत्युनाः च पुरोहीतम् त्रिषन्धे प्रेहिसेन याजया मित्रान् प्रपद्यस्व त्रिषन्धे समधात्वमित्रान् परिवारय त्रिषदाच्च प्रणुत्तानाम् मामीषाम् मोजिकश्च न श्रीपदीयुसंवादत्वमित्राणामवोऽस्मिताः मुह्यम् त्वद्यामोऽसेनाः अमित्राणान्यर्बुदे मूढा अमित्राण्यर्बुदे जये राम्बरम् वरम् अनया जहि सेनया यश्च गवजी यश्चागवचो मित्रो यश्चाज्वरि जापाशैः कलवाशैरत्मनाभिरदर्शना ये भर्मिणो ये मनो अमित्राय च भर्मिणः सर्वांस्ताम् अर्बुदे हतान् स्वानोदन्तु भूम्याम् ये रथिनो ये रथाः साधाय च साधिनः सर्वान् दन्तु तान् हतान् वृद्धाः सहस्रगुणपाशेतामाभित्री सेनाः समरे वधानाः निविद्धाजागृता मर्माभिधम् रोरोवतम् सुवर्णैरदन्तो दुश्चितम् हृदम् शयानम् यदि माम् प्रतीमाहूतिममित्रो नो युत्सति याम् देवानुतिष्ठम् दिनस्या नास्ति विराधरम् तयेन्द्रो हन्तुरत्र राज्येन त्रिषन्धिना ओम् इति एकादशम् काण्डम् समाप्तम्।